अत तैत्रीय आरण्यः प्रथम प्रश्न प्रारंभः भद्रं दधातु ॐ शान्ति शान्ति शान्तिः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपः सर्वाः अस्मादस्मादितोमुतः अग्निर्वायुश्च सूर्यश्च सहसं च स्करर्धिजा वायुवश्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवेर्भुवनसोवरेः पुत्रवत्त्वाय मे सुता महानाम्नेर्महामानाः महसो महसस्वः देवेः पर्जन्यसोवरेः पुत्रवत्त्वाय मे सुता अपाश्नुष्णिमपारक्षः अपाश्नुष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितो हित वज्रं देवीर्जेतादिश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः सुमृळीका सरस्वती मा देव्योमसंदृशि स्मृतिः प्रत्यक्षमैतिह्यम् हनुमानश्चतुष्टयम् एतैरादित्यमण्डलम् सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण स्मृतम् कालविशेषणम् नदीव प्रभवात् काचित् अक्षय्यात्स्यन्दते यथा तान्नद्योऽभिसमायन्ति सौरः सतेन निवर्तते एवन्नानासमुत्थानाः कालाः संवत्सरग्श्रिताः अणुषश्च महषश्च सर्वे समभयन्त्रितम् सतैः सर्वैः समाविष्टः गोरुः सन्न निवर्तते अधिसंवत्सरम् विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढः प्रविश्यते संवत्सरः प्रत्यक्षेण नाधिसत्त्वः प्रदृश्यते पटरो विक्रिधः पिङ्गः एतद्वरुणलक्षणम् यत्रैतदुपदृश्यते सहस्रम् तत्र नीयते एकगम् हि शिरो नानामुखे कृत्स्नम् तदृतुलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितम् ते वदिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रम् ते अन्यद्यजतम् ते अन्यत् विषुरूपे अहने द्यौरिवासि विश्वा हि माया अवसि स्वधावः भद्राते पूषण्यः रातिरस्त्विति नात्र भुवनम् न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमम् विद्यात् एतद्वै संवत्सरस्य प्रियतमगम् रूपम् योऽस्य महानर्थ उत्पत्स्य मानो भवति इदम् पुण्यम् कुरुष्वेति तमाहरणम् दद्यात् साकम् जानागुम् सप्तथमाहुरेकजम् षडुद्यमारिषयो देवजाति तेषामिष्टानि विहितानि धामशः स्थात्रेरेजन्ते विकृतानि रूपशः ओनुमर्या अमिथितः सखा सखायमब्रवीत् जहाको अस्मदीशते
यस्तित्याजसखिविदघुम् सखायम् न तस्य भाच्यपि भागो अस्ति यदि गुम् शृणोत्यलकगुम् शृणोति न हि प्रवेदसुकृतस्य पन्थामिति ऋतुरृतुनानुद्यमानः इननादाभिधावः षष्टिश्च त्रिगुंशका बल्गाः शुक्लकृष्णौ च शाष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमूनादयतेत्यन्यान् अमोगिश्च परिरक्षतः एतावाचः प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणम् कालपर्यये विशेषणम् तु वक्ष्यामः ऋतूनाम् तन्निबोधत शुक्लवासारुद्रगणः ग्रीष्मेणा वर्तते सह निजहन् पृथिवीगुम् सर्वाम् ज्योतिषाः प्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधत संवत्सरेणम् कर्मफलम् वर्षाभिर्ददतागुंसः अदुःखो दुःखचक्षुरिव पद्मापीत इव दृश्यते शीतेनाव्यथयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषी या वै प्रजाभ्रग्दृश्यन्ते संवत्सरात्ताभ्रग्दृश्यन्ते याः प्रतिष्ठन्ते संवत्सरे ताः प्रतिष्ठन्ते वर्षाभ्य इत्यर्थः अक्षिदुःखोत्थितस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाद्गणम् नास्ति ऋभूणाम् तन्निबोधत कनकाभानिवासागुंसि अहतानि निबोधत अन्नमश्नीतमृज्मीत अहम्बो जीवनप्रदः एतावाचः प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधोऽन्वन्तो भिघ्नन्त इव पातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सह ददृशेह अवध्वस्तैर्वस्तिवर्णैरिव विशिखासः कपर्दिनः अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्येव लोहिनी हेमतश्चक्षुषी विद्यात् अक्ष्मयोः क्षिपणोरिव दुर्भिक्षम् देवलोकेषु मनोनामुदकम् गृहे एतावाचः प्रवदन्तीः वैद्युतो यान्ति शैशिरीः ता अग्निः पवमाना अन्वयेक्षत इह जीविकामपरिपश्यन् तस्येषा भवति विहेहवस्व तपसः मरुतः सौर्यत्वचः शर्म सप्रथा आवृणे अतिताम्राणि वासागुंसि अष्टिवज्रिशतघ्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकच्चन विद्यते दिव्यस्यैका धनुरार्त्निः पृथिव्यामपराश्रिता तस्येन्द्रोपम्रिरूपेण धनुर्ज्यामछिनत्स्वयम् तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव शृङ्गोर्भारिहस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरार्त्निः शिर उत्पिपेष सप्रवर्ग्यो भवत् तस्माद्यः सप्रवर्ग्येण यज्ञेन युजते रुद्रस्य स शिरः प्रतिदधाति नैनगुम् रुद्र आरुको भवति य एवम् वेद अत्योर्ध्वाक्षोतिरश्चात् शिशिरः प्रदृश्यते नैव रूपन्न वासागुंसि
न चक्षः प्रतिदृश्यते अन्योन्यम् तु न हि व्यस्रातः सतस्तद्देवलक्षणम् लोहितोऽक्ष्निसारशीर्ष्णिः सूर्यस्योदयनम् प्रति त्वम् करोषिण्यञ्जलिकाम् त्वम् करोषि निजानुकाम् निजानुकामेऽन्यञ्जलिका अमेवाचमुपासतामिति तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधाम् ब्राह्मण आप्नोति य एवम् वेद स खलु संवत्सर एतैः सेनानिभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्येषा भवति अवद्रप्सो अगुंशुमतीमतिष्ठत् या नः कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रश्च्याधमन्तम् उपस्नुहितम् रमणामथद्रामिति एतयैवेन्द्रः सलावृक्या सह असुरान् परिवृश्यति पृथिव्यगुंशुमति तामन्ववस्थितः संवत्सरो दिवम् च नैवम् विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्याताम् यो द्रुह्यति भ्रश्यते स्वर्गाल्लोकात् इत्युतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अत ऊर्ध्वगुंस निर्वचनाः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कश्यपोष्टमः समहामेरुन्न जहाति तस्येषा भवति यत्ते शिल्पम् कश्यपरोचनावत् इन्द्रियावत्पुष्कलम् चित्रभानो यस्मिन् सूर्या अर्पिता सप्तसाकम् तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति भ्रस्ता कर्मकृतिवैवम् प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः अपश्यमहमेतान् सप्तसूर्यानिति पञ्चकर्णो वात्स्यायनः सप्तकर्णश्च प्राक्षिः आनुश्रविक एव नौ कश्यप इति उभौ वेदयिते न हि सेतुमिव महामेरुम् गन्तुम् अपश्यमहमेतत्सूर्यमण्डलम् परिवर्तमानम् दार्यः प्राणत्रातः गच्छन्तमहामेरुम् एकम् चाजहतम् भ्राजपटरपतङ्गानिहने तिष्ठन्नातपन्ति तस्मादिहतप्त्रितपाः अमुत्रेतरे तस्मादिहातप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पथिभिर्दक्षिणावान् ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तर्त्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तहोतारऋत्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम् नायः दिग्भ्राजऋतोऽं करोति एतयैवावृता सहस्रसूर्यताया इति वै शम्पायनः कस्येषा भवति यद्याव इन्द्रते शतगुं शतम् भूमेः पुरास्योः नत्वा वज्रेण सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति
नानालिङ्गत्वादृतो नान्नानासौर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात ऊर्ध्वम् तेषामेषा भवति चित्रम् देवानामुदगागनीकम् चक्षर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षम् सूर्य आत्मा जगतस्तस्थुषश्चेति क्वेदमभ्यन्निविशते क्वायगुम् संवत्सरो मिथः त्वाहः क्वेजम् देवरात्री त्वमासारुतवश्रिताः अर्धमासा मुहूर्ताः निमेषास्त्रुटिभिः सह क्वे मा आपो निविशन्ते यदितो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यपः प्रपद्यन्ते विद्युत्सूर्ये समाहिता अनवर्णे इमे भूमि इयञ्चासौ च रोदसे किग्स्विदत्रान्तरा भूतम् येनेमे विधृते उभे विष्णुना विधृते भूमि इति वत्सस्य वेदना इरावतेधेनुमतेः भूतम् सूयवसिने मनुषे दशस्ये व्यष्टभ्राद्रोदसे विष्णवेते दाधर्थपृथिवीमभितो मयूखैः किम् तद्विष्णोर्बलमाहुः कादेप्तिः किम् परायणम् एको यद्धारयद्देवः रेजते रोदसी उभे पाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणम् पृच्छामि त्वापरम् नृत्यम् अवमम् मध्यमम् च तम् लोकम् च पुण्यपापानाम् एतत्पृच्छामि सम्प्रति अमुमाहुः परम् नृत्यम् पवमानम् तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परम् नृत्यम् पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निम् च सम्प्रति पृच्छामि त्वा पापकृतः यत्र जातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्थासको गृहान् कश्यपाद्विदिताः सूर्याः पापान्निर्घ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपाण्यपादकेशासः तत्र तेजो निजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमानाः स्वकर्मभिः आशादिकाः क्रिमय इव ततः पूयन्ते वासवैः अपैतम् मृत्युञ्जयति य एवम् वेद सखैवैवम् विद्ब्राह्मणः दीर्घश्रुत्तमो भवति कस्य पश्यातिथिः सिद्धगमनः सिद्धागमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्हदीर्घश्रुत्तमः इन्द्रस्य घर्म अतिथिरिति कश्यपः पश्यको भवति यत्सर्वम् परिपश्यतीति सौक्ष्म्यात् अथाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेन यसुपथा राजे अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनः भूयिष्ठान्तेन उक्तिम् विधेमेति अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः
वैश्वानरो नर्यापाश्च पङ्क्तिराधाश्च सप्तमः निसर्पेवाष्टमोऽग्नीनाम् एतेष्टौ वसवः क्षितादिति यथत्वेवाग्नेरर्चिर्वर्णविशेषाः नीलार्चिश्च पीतका आर्चिश्चेति अथवायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमानाव्यवधाताः याश्च वासुकि वैद्युताः रजताः परुषाः श्यामाः कपिला अतिलोभिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनम् वैद्युतो हि नस्ति य एवम् वेद सहोवाचव्यासः पाराशर्यः विद्युद्वधमेवाहम् मृत्युमेच्छमिति न त्वकामगम् हन्ति य एवम् वेद अथ गन्धर्वगणाः स्वानभ्राट् अङ्गारिर्बम्भारिः हस्तः सुहस्तः कृशानर्विश्वावसुः मूर्धन्वान् सोऽर्यवर्चाः कृतिरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्गरोहिनस्ति य एवम् वेद गौरीमिमायसलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूभिषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अथ निगदव्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसोधोपयः श्वापयो गृहमेधाश्चेत्येते ये चेमे शिमि विद्विषः पर्जन्याः सप्त पृथिवीमभिवर्षन्ति वृष्टिभिरिति एतयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमोल्लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिम् पर्जन्या जिन्वन्ति दिवम् जिन्वन्त्यग्नय इति यदक्षरम् भूतकृतम् विश्वे देवा उपासते महर्षिमस्य गोप्तारम् जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्ता सह ब्रह्मणा वीर्यावता शिवानः प्रदिशो दिशः तच्छञ्जो रावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे सोमपा असोमपा इति निगदव्याख्याताः सहस्रवृतियम् भूमिः परम् व्योम सहस्रवृत् अश्विना भृज्यो ना सत्या विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योम मिथुनन्ता अतुर्यथुः पुत्रो बृहस्पति रुद्रः सरमा इति स्त्री पुमाम् शुक्रम् वा मन्यद्यजतम् वा मन्यत् विषरूपे अहनेद्यौरिवस्थः विश्वाहि माया अवसस्वधावन्तौ भद्रावाम् पोषणा विहरातिरस्तु वासात्यौ चित्रौ जगतो निधानौ या वा भूमे च रथः सगुम् सखायौ तावश्विना रासभाश्वाहवम् मे शुभस्पती आगतगम् सोऽर्यजासः त्युग्रोहभुज्यमश्विनोदमेघे रजन्न कश्चिन्ममृवा अवाहाः तमोहसुर्णौभिरात्मन्वतीभिः
अन्तरिक्षप्रद्भिरपोदकाभिः तिस्रः क्षपस्त्रिरहातिव्रजद्भिः नासत्या भुज्यमोहथः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरथैः शतपद्भिः षडश्वैः सवितारम्बितन्वन्तम् अनुबध्नातिशाम्बरः आपपूरुषम् वरश्चैव सवितारे पशोऽभवत् जगुंसतृप्तम् विदित्वैव बहुसोमगिरम् वशी अन्वेति तुग्रो वक्रिगान्तम् आयसो यान्त् सोमतृप्सुषु ससङ्ग्रामस्तमोऽद्योद्योतः पाचोगाः पिपाति तत् स तद्गोभिस्तवात्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौ स्थो अश्विना ते एतेद्युः पृथिव्योः अहरहर्गर्भम् दधाथे तयोरेतौ वत्सावहो रात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अह्नोऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्मा च नेहारश्च वृत्रस्योष्मा वैद्युतस्य नेहारः तौ तावेव प्रतिपद्येते सेयगम् रात्रि गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणम् यद्रात्रौ रश्मयः यथा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणम् प्रजयिष्णः प्रजया च पशुभिश्च भवति य एवम् वेद एतमुद्यन्तमपि यन्तम् चेति आदित्यः पुण्यस्य वत्सः अथ पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते वितैषाम् प्रत्नो अभिरक्षति व्रतम् महः समुद्रम् वरुणस्तिरोदधे धीराजिच्छे कुर्धरुणेष्वारभम् पवित्रम् ते विततम् ब्रह्मणस्पते प्रभुर्गात्राणि पर्येष विश्वतः अतत्ततनोर्नतगामो अश्नुते श्रुताशयिद्वहन्तस्तत्समासत ब्रह्मा देवानाम् असतः सद्येततक्षुः ऋषयः सप्तात्रिश्चयत् सर्वे त्रयो अगस्त्यश्च नक्षत्रैः सङ्कृतोपसन् अथ सवितुश्यावाश्वस्यावर्तिकामस्य अमीजरक्षा निहिता स उच्चा नक्तम् ददृश्रे कुहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकशक्चन्द्रमा नक्षत्रमेति तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तत्सवितुर्वृणीमहे वयम् देवस्य भोजनम् श्रेष्ठगम् सर्वधातमम् तुरम्भगस्य धीमहि अपागोहत सवितातृभीन् सर्वान् दिवो अन्धसः नक्तन्तान्यभवम् दृशे अस्थ्यस्थ्ना सम्भविष्यामः नाम नामैव नाम मे न पुगुंसकम् पुमाभिस्त्र्यस्मि स्थावरोऽस्म्यथ जङ्गमः यजेयक्षयष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अनोबन्ध्योऽस्म्यहम् विभुः स्त्रियः सतेः ता उमे पुंस आहुः पश्य दक्षण्वान्न विचेतदन्धः कर्यः पुत्रः स इमाचिकेत यस्ताभिजानात्सवितुः पिता सत्
अन्धो मणिमविन्दत् तमनङ्गुलिरावयत् अग्रेवः प्रत्यमुञ्चत् तमजिह्वा असश्चत ऊर्ध्वमूलमवाच्छाखम् वृक्षयो वेदसम्प्रति न स जातु जनश्रद्दध्यात् भृत्यर्मा मारजादितिः हसितम् मृदितम् गीतम् वीणापणबलासितम् मृतम् जीवम् च यत्किञ्चित् अङ्गानि स्वेव विद्धि तत् अदृश्यभ्यस्तृश्यध्यायत् अस्माज्जाता मे मिथोचरन् पुत्रो निरृत्या वै देहः अचेतायश्च चेतनः शतम् मणिमविन्दत् सोऽनङ्गुनिरावयत् सोऽग्रीवः प्रत्यमुञ्चत् सो जिह्वो असश्चत नैतमृषिम् विदित्वा नगरम् प्रविशेत् यदि प्रविशेत् मिथौ चरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्ने रथम् तिष्ठ एकाश्वमेकयोजनम् एकचक्रमेकधुरम् वा तद्ध्राजिगतिम् विभो नरिष्यति न व्यथते नास्याक्षो यातु सज्जति यच्छ्वेतान्रोहितागिश्चाग्नेः रथे युक्त्वाधितिष्ठति एकया चदशभिश्च स्वभूते द्वाभ्यामिष्टये विगुंशत्या च तिसृभिश्च वहसे त्रिगुंशता च नियुद्भिर्वाय विहता विमुञ्च आतनुष्व प्रतनुष्व उद्धमाधमसन्धम आदित्ये चन्द्रवर्णाना गर्भमाधे हियः पुमान् इतस्यित्तगुंसोऽद्यगतम् चन्द्रमसे रसङ्कृधि पारादञ्जनजाग्रेऽग्निम् य एको रुद्र उच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतम् निबोधत आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मा त्वा केचिन्निजे मुरिन्नपाशिनः दधन्वेवता इह मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा केचिन्निजे मुरिन्नपाशिनः दधन्वेवता इमि अणुभिश्च महद्भिश्च निघृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुग् अग्निर्विभ्राष्टिवसनः वायुश्वेतसि कद्रुकः संवत्सरो विषोवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगम् सुब्रह्मण्योगम् सुब्रह्मण्याम् इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणश्वस्य मेने गौरावस्कन्दिन्नहल्यायै जार कौशिकब्राह्मणगौतमब्रुवाण अरुणाश्वा इहागताः वसवः पृथिभिक्षितः अष्टौ दिग्वाससोऽग्नजः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वास्ताम्ररथाः ताम्रवर्णास्तथासिताः दण्डहस्ताः खादग्गतः इतो रुद्राः पराङ्गताः उक्तग्निस्थानम् प्रमाणम् च पुरयित बृहस्पतिश्च सविता च विश्वरूपैरिहागता रथेनोदकवर्त्मना अप्सुषा इति तद्वयोः उक्तो वेषो वा सागुंसि च कालावयमानामितः प्रतीज्या वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दम् करोतीति वासिष्ठो रोहिणो मीमागुंसाम् चक्रे तस्यैषा भवति वाश्रेव विद्युदिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अष्टयोनिमष्टपुत्रा
अष्टपत्नीमां महीनीम् अहं वेदन मे मृत्युः न च मृत्युरघाहरत् अष्टयोऽन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेदन मे मृत्युः न च मृत्युरघाहरत् अष्टयोनीमष्टपुत्राम् अष्टपत्नीमं दिवम् अहं वेदन मे मृत्युः न च मृत्युरघाहरत् सुत्रामाणं महीमूषो अदितिर्द्योरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परि देवा उपप्रैत्सप्तभिः परामार्ताण्डमास्यत् सप्तभिः पुत्रैरदितिः उपप्रैत् पूर्यञ्युगम् प्रजायै मृत्यवेतत् परामार्ताण्डमाभरदिति काननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वागिश्चेत्येते हिरण्यगर्भो हगुंसः शुचिषत् ब्रह्मजज्ञानन्तदित्पदमिति गर्भः प्राजापत्यः अथ पुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषाम् भूतानाम् प्राणानादायो देति मामे प्रजाया मा पशूनाम् मा मम प्राणानादायो दगाः असौ योऽस्तमेति स सर्वेषाम् भूतानाम् प्राणानादायास्तमेति मामे प्रजाया मा पशूनाम् मा मम प्राणानादायास्तङ्गाः असौ य आपूर्यते स सर्वेषाम् भूतानाम् प्राणैरापूर्यते मामे प्रजाया मा पशूनाम् मा मम प्राणैरापूरिष्ठाः असौ यो पक्षीयते स सर्वेषाम् भूतानाम् प्राणैरपक्षीयते मामे प्रजाया मा पशूनाम् मा मम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजाया मा पशूनाम् मा मम प्राणैरपप्रसृपतमोत्सृपत इमे मासाश्चार्धमासाश्च सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजाया मा पशूनाम् मा मम प्राणैरपप्रसृपतमोत्सृपत इमऋतवः सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजाया मा पशूनाम् मा मम प्राणैरपप्रसृपतमोत्सृपत अयघुं संवत्सरः सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजाया मा पशूनाम् मा मम प्राणैरपप्रसृपमोत्सृप इदमहः सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजाया मा पशूनाम् मा मम प्राणैरपप्रसृपमोत्सृप इयदुं रात्रिः सर्वेषाम् भूतानाम् प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजाया मा पशूनाम् मा मम प्राणैरपप्रसृपमोत्सृप ॐ भूर्भुवः स्वः एतद्वो मिथुनम् मानो मिथुनगुं रेध्वम् अथादित्यस्याष्टपुरुषस्य पशूनामादित्यानागस्थाने स्वतेजसाभानि रुद्राणामादित्यानागस्थाने स्वतेजसाभानि आदित्यानामादित्यानागस्थाने स्वतेजसाभानि सतागुं सत्यानाम् आदित्यानागस्थाने स्वतेजसाभानि अभिधून्वतामभिघ्नताम् वातवताम् मरुताम् आदित्यानागस्थाने स्वतेजसाभानि प्रभूणामादित्यानागस्थाने स्वतेजसाभानि विश्वेषाम् देवानाम्
आदित्यानागस्थाने स्वतेजसाभाने संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेजसाभाने ॐ भूर्भुवः स्वः प्रश्नयो वो मिथुनम् मानो मिथुनदुम् रेड्वाम् आरोगस्य स्थाने स्वतेजसाभाने भ्राजस्य स्थाने स्वतेजसाभाने पटरस्य स्थाने स्वतेजसाभाने पतङ्गस्य स्थाने स्वतेजसाभाने स्वर्णरस्य स्थाने स्वतेजसाभाने ज्योतिषीमतस्य स्थाने स्वतेजसाभाने विभासस्य स्थाने स्वतेजसाभाने कश्यपस्य स्थाने स्वतेजसाभाने ॐ भूर्भुवः स्वः आपो वो मिथुनम् मानो मिथुनगुम् रेढ्वम् अथ वायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमानानागुम् रुद्राणागस्थाने स्वतेजसाभाने व्यवदातानागुम् रुद्राणागस्थाने स्वतेजसाभाने वासुकिवैद्युतानागुम् रुद्राणागस्थाने स्वतेजसाभाने रजतानागुम् रुद्राणागस्थाने स्वतेजसाभाने परुषाणागुम् रुद्राणागस्थाने स्वतेजसाभाने श्यामानागुम् रुद्राणागस्थाने स्वतेजसाभाने कपिलानागुम् रुद्राणागस्थाने स्वतेजसाभाने अधिरोहितानागुम् रुद्राणागस्थाने स्वतेजसाभाने ऊर्ध्वानागुम् रुद्राणागस्थाने स्वतेजसाभाने अवपतन्तानागुम् रुद्राणागस्थाने स्वतेजसाभाने वैद्युतानागुम् रुद्राणागस्थाने स्वतेजसाभाने प्रभ्राजमानेनागुम् रुद्राणेनागस्थाने स्वतेजसाभाने व्यवदातेनागुम् रुद्राणेनागस्थाने स्वतेजसाभाने वासुकिवैद्युतेनागुम् रुद्राणेनागस्थाने स्वतेजसाभाने रजतानागुम् रुद्राणेनागस्थाने स्वतेजसाभाने परुषाणागुम् रुद्राणेनागस्थाने स्वतेजसाभाने श्यामानागुम् रुद्राणेनागस्थाने स्वतेजसाभाने कपिलानागुम् रुद्राणेनागस्थाने स्वतेजसाभाने अतिलोहितेनागुम् रुद्राणेनागस्थाने स्वतेजसाभाने ऊर्ध्वानागुम् रुद्राणेनागस्थाने स्वतेजसाभाने अवपतन्तेनागुम् रुद्राणेनागस्थाने स्वतेजसाभाने वैद्युतेनागुम् रुद्राणेनागस्थाने स्वतेजसाभाने ॐ भूर्भुवः स्वः रूपाणि वो मिथुनम् मानो मिथुनगुम् रेड्वम् अथाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेजसाभाने जातवेदस उपदिश्यस्य स्थाने स्वतेजसाभाने सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसाभाने अजिराप्रभव उपदिश्यस्य स्थाने स्वतेजसाभाने वैश्वानरस्यापरदिश्यस्य स्थाने स्वतेजसाभाने नर्यापस उपदिश्यस्य स्थाने स्वतेजसाभाने पङ्क्तिराधस उदग्दिश्यस्य स्थाने स्वतेजसाभाने विसर्पिण उपदिश्यस्य स्थाने स्वतेजसाभाने ॐ भूर्भुवः स्वः दिशो वो मिथुनम् मानो मिथुनगुम् रेड्वम् दक्षिणपूर्वस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्य विसर्पे नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादे नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिश्य विषादे नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि शतक्रतमित्येते इन्द्रघोषा वो वसुभिः पुरस्तादुपदधताम् मनोजवसो वः पितृभिर्दक्षिणत उपदधताम् प्रचेता वो रुद्रैः पश्चादुपदधताम् विश्वकर्मा व आदित्यैरुत्तरत उपदधताम् त्वष्टा वो रूपैरुपरिष्टादुपदधताम् साम् ज्ञानम् वः पश्चादिति आदित्यः सर्वोऽग्निः पृथिव्याम् वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमादिक्षो नक्षत्राणि स्वलोके एवाह्येव एवाह्यग्ने एवाहि वायो
एवाहि इन्द्र एवाहि पूषन् एवाहि देवाः आपमापामपः सर्वाः अस्मादस्मादितोमुतः अग्निर्वायुश्च सूर्यश्च सहसंचस्करर्धिजा वायुश्वारश्मिपतजः अरेच्छात्मानो अद्रुहः देवेर्भुवनसूवरेः पुत्रवत्त्वाजमे सुता महानाम्नेर्महामानाः महसो महसस्वः देवेः पर्जन्यसूवरेः पुत्रवत्त्वाजमे सुता अपाश्निष्णिमपारक्षः अपाश्निष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवेरितोहित वज्रम् देवेरजेतागिश्च भुवनम् देवसूवरेः आदित्यानदितिम् देवीम् योनिनोर्ध्वमुदेशत भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्णुवागुंसस्तनुभिः यशेम देवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुंशतधाहि समाहितासो सहस्रधायसम् शिवा नः सन्तमा भवन्तु दिव्या आप ओषधयः सुमृणीका सरस्वती माते व्योमसन्दृशि रूपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पुषुमान् भवति चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पुषुमान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनम् वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनम् वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनम् वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनम् वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनम् वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवम् वेद योऽप्सुनावम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति
इमे वै लोका अप्सु प्रतिष्ठिताः तदेषाभ्यनोक्ता अपागुम् रसमुदयगुम् सन् सूर्ये शुक्रगुम् समाभृतम् अपागुम् रसस्य यो रसः तम् वो गृह्णाम्युत्तममिति इमे वै लोका अपागुम् रसः ते मुष्मिन्नादित्ये समाभृताः जानुदघ्नीमुत्तरवेदीम् खात्वा अपाम् पूरयित्वा गुल्फदघ्नम् पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्स्तीर्य तस्मिन् विहायसे अग्निम् प्रणीयोपसमाधाय ब्रह्मवादिनो वदन्ति तस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययम् चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु असो आहुः सर्वेषु यज्ञक्रतुष्मिति एतद्धस्म वा आहुः षण्डिराः कमग्निम् चिनुते सक्रियमग्निम् चिन्वानः संवत्सरम् प्रत्यक्षेण कमग्निम् चिनुते सावित्रमग्निम् चिन्वानः अमुमादित्यम् प्रत्यक्षेण कमग्निम् चिनुते नाचिकेतमग्निम् चिन्वानः प्राणान् प्रत्यक्षेण कमग्निम् चिनुते चातुर्होत्रियमग्निम् चिन्वानः ब्रह्मप्रत्यक्षेण कमग्निम् चिनुते वैश्वसृजमग्निम् चिन्वानः शरीरम् प्रत्यक्षेण कमग्निम् चिनुते उपानुवाक्यमाशुमग्निम् चिन्वानः इमान् लोकान् प्रत्यक्षेण कमग्निम् चिनुते इममारुणकेतुकमग्निम् चिन्वान इति यदेवासौ इतश्चामुतश्चाव्यतिपाति तमिति यो अग्नेर्मिथूयावेद मिथुनवान् भवति आपो वा अग्नेर्मिथूयाः मिथुनवान् भवति य एवम् वेद आपो वा इदमासाम् शरीरमेव स प्रजापतिरेकः पुष्करपर्णे समभवत् तस्यान्तर्मनसि कामः समवर्तत इदगुम् सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनोक्ता कामस्तदग्रे समवर्तताधि मनसोरेतः प्रथमम् यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रदेश्या कवचो मनीषेति उपैनम् तदुपनमति यत्कामो भवति य एवम् वेद स तपोतप्यत स तपस्तप्त्वा शरीरमधूनुत तस्य जन्मागुम् समासीत् ततो ऋणाः केतवो वातर्शनार्षय उदतिष्ठन् येन खा आह ते वै खानसाः ये बाला आह ते बालखिल्याः यो रसः सोपाम् अन्तरतः कोर्मम् भूतगम् सर्पन्तम् तमब्रवीत् मम वेत्त्वम् मागुंसा समभूत् नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वम् स सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठत् तमब्रवीत् त्वम् वै पूर्वगम् समभूः त्वमिदम् पूर्वः कुरुष्वेति स इत आदायापः अञ्जलिना पुरस्तादुपादधात् एवाह्येवेति तत आदित्य उदतिष्ठत् सा प्राचेदिक् अथारुणः केतुर्दक्षिणत उपादधात् एवाह्यग्न इति ततो वा अग्निरुदतिष्ठत् सा दक्षिणादिक् अथारुणः केतुः पश्चादुपादधात् एवाहि वायो इति ततो वायुरुदतिष्ठत् सा प्रतिचेदिक् अधारुणः केतुरुत्तरत उपादधात् एवाहीन्द्रेति ततो वा इन्द्र उदतिष्ठत् सोदे चेदिक्
अधारुणः केतुर्मध्य उपादधात् एवाहि पूषन्निति ततो वै पूषोदतिष्ठत् सेयम् दिक् अधारुणः केतुरुपरिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्याः पितरः गन्धर्वाप्सरसश्चोदतिष्ठन् सोऽर्ध्वादिक् या विप्रुषो विपरापतन् ताभ्योऽसुरारक्षागुंसि पिशाचाश्चोदतिष्ठन् तस्मात्ते पराभवन् विप्रभ्यो हि ते समभवन् तदेषाभ्यनोक्ता आपो हयद्बृहतेर्गर्भमायन् दक्षम् दधाना जनयन्ते स्वयम्भम् तत इमेऽध्यसृज्यन्त सर्गाः अद्भ्यो वा इदगम् समभूत् तस्मादिदगम् सर्वम् ब्रह्म स्वयम्भिरि तस्मादिदगम् सर्वगम् शिथिलमिव ध्रुवमिवाभवत् प्रजापतेर्वावदत् आत्मनात्मानम् विधाय तदेवानुप्राविशत् तदेषाभ्यनोक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वाः प्रदिशो दिशश्च प्रजापतिः प्रथमजा ऋतस्य आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्य तदेवानुप्रविशति य एवम् वेद चतुष्टय आपो गृह्णाति चत्वारि वा अपागम् रूपाणि मेघो विद्युत् स्तनयित्रुर्वृष्टिः तान्येवावरुन्धे आतपतिवर्ष्या गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवर्चस्या आपः मुखत एव ब्रह्मवर्चसमवरुन्धे तस्मान्मुखतो ब्रह्मवर्चसितरः कोऽप्या गृह्णाति तादक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोऽर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तेर्गृह्णाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तेरिवोद्गतेरिव आकोजतेरिव धावन्तेः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोऽर्ध ओजस्वितरः सम्भार्या गृह्णाति तामध्य उपदधाति इयम् वै सम्भार्याः अस्यामेव प्रतिष्ठते पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असौ वै पल्वल्याः अमुष्यामेव प्रतिष्ठति दिक्षोपदधाति दिक्षु वा आपः अन्नम् वा आपः अद्भ्यो वा अन्नम् जायते यदेवाद्भ्योऽन्नम् जायते तदवरुन्धे तम् वा एतमरुणाः केतवो वातरशनार्षयो चिन्वन् तस्मादारुणकेतुकः तदेषाभ्यनोक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागम् शतधाहि समाहितासौ सहस्रधाय समिति शतशश्चैव सहस्रशश्च प्रतिष्ठति य एतमग्निम् चिनुते यगुचैनमेवम् वेद जानुदघ्नीमुत्तरवेदीम् खात्वा अपाम् पूरयति अपागम् सर्वत्वाय पुष्करपर्णगम् रुक्मम् पुरुषमित्युपदधाति तपो मे पुष्करपर्णम् सत्यगम् रुक्मः अमृतम् पुरुषः एतावद्वावास्ति यावदेतत् यावदेवास्ति तदवरुन्धे ओर्ममुपदधाति अपामेव मेधमवरुन्धे अथो स्वर्गस्य लोकस्य समष्ट्ये आपमापामपः सर्वाः अस्मादस्मादितोमुतः अग्निर्वायुश्च सौर्यश्च सहसम् च स्करद्भिगा इति वायुरश्मारश्मिपतयः लोकम् पृणच्छिद्रम् पृणा
यास्तिस्रः परमजाः इन्द्रघोषा वो वसुभिरेवाह्येवेति पञ्चचितय उपदधाति पान्थोऽग्निः यावानेवाग्निः कञ्चिनुते लोकम् मृणया द्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयम् पादः अन्तरिक्षम् पादः योः पादः दिशः पादः अरोरजाः पादः यराज्येव प्रतितिष्ठति य एतमग्निम् चिनुते यगुचैनमेवम् वेद अग्निम् प्रणीयोपसमाधाय तमभितजेता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे च दुर्मास्येषु अथो आहुः सर्वेषु यज्ञक्रतुष्विति अथः स्वाहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निरित्यननुषङ्गम् मन्यामहे नाना वा एतेषाम् वीर्याणि कमग्निम् चिनुते क्षत्रियमग्निम् चिन्वानः कमग्निम् चिनुते सावित्रमग्निम् चिन्वानः कमग्निम् चिनुते नाचिकेतमग्निम् चिन्वानः कमग्निम् चिनुते चातुर्होत्रियमग्निम् चिन्वानः कमग्निम् चिनुते वैश्वसृजमग्निम् चिन्वानः कमग्निम् चिनुते उपानुवाक्यमाशुमग्निम् चिन्वानः कमग्निम् चिनुते इममारुणकेतुकमग्निम् चिन्वान इति वृषा वा अग्निः वृषाणौ सद्यस्थालयेत् हन्येतास्य यज्ञः तस्मान्नानुषज्यः सोत्तरवेदिषु क्रतुषु चिन्वेत उत्तरवेद्यागिह्यग्निश्चीयते प्रजाकामश्चिन्वेत प्राजापत्यो वा एषोऽग्निः प्राजापत्याः प्रजाः प्रजावान् भवति य एवम् वेद पशुकामश्चिन्वेत साम् ज्ञानम् वा एतत्पशूनाम् यदापः पशूनामेव सम् ज्ञानेऽग्निम् चिनुते पशुमान् भवति य एवम् वेद वृष्टिकामश्चिन्वेत आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवम् वेद आमया वै चिन्वेत आपो वै भेषजम् भेषजमेवास्मै करोति सर्वमाजुरेति अभिचरग्निश्चिन्वेत वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति श्रुत एनम् तेजस्कामो दशस्कामः ब्रह्मवत्यसकामः स्वर्गकामश्चिन्वेत एतावद्वा वास्ति यावदेतत् यावदेवास्ति तदवरुन्धे तस्येतद्व्रतम् वर्षति न धावेत् अमृतम् वा आपः अमृतस्यानन्तरित्ये नाप्सुमोत्रपुरेशम् कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यम् बाधितिष्ठेत् एतस्याग्नेरनभ्यारोहाय न कोर्मस्याश्नीयात् मोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निम् चिनुते य उचैनमेवम् वेद इमानुकम् भुवनाशेषधेम इन्द्रश्च विश्वे च देवाः यज्ञम् च नस्तन्वम् च प्रजाम् च आदित्यैरिन्द्रः सहसेषधातु आदित्यैरिन्द्रः सगणो मरुद्भिः अस्माकम् भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादीम् दुःखनिधनाम् प्रतिमम् च स्वस्वाम् पुराम् मरीचयस्वायम्भुवाः ये शरीराण्यकल्पयन् ते देहम् कल्पयन्तो मा च ते ख्यास्मदीर्षत् उत्तिष्ठतमास्वप्त अग्निमिच्छध्वम् भारताः राज्ञः सोमस्य दृप्ता सह
सौर्येण सयुजोषसः युवासुवासाः अष्टाचक्रानवद्वारा देवानाम् पुरयोध्या तस्यागम् हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः यो वैताम् ब्रह्मणो वेद अमृतेनावृताम् पुरीम् तस्मै ब्रह्म च आयुः कीर्तिम् प्रजाम् ददुः बिभ्राजमानागम् हरिणीम् यशसा सम्परिवृताम् पुरगम् हिरण्मयीम् ब्रह्मा निवेशा पराजिता पराङेत्यज्यामयी पराङेत्यनाशकी इह चामुत्र चान्वेति विद्वान् देवासुरानुभयान् यत्कुमारी मन्द्रयते यद्योषिद्यत्पतिव्रताः हरिष्टम् यत्किञ्च क्रियते अग्निस्तदनुवेधति अश्रुतासश्रुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निम् च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्च ऋषिभिरदात् वृष्णिभिः अपेतवीतवि च सर्पतातः ये त्रस्थपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तम् यमो ददात्मवसानमस्मै नृगुणन्तु नृपात्वर्यः अकृष्टा ये च कृष्टजाः कुमारेषु कनीनेषु जारिणीषु च ये हिताः रेतः पीता आण्ड्रपीताः अङ्गारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेहम् यमराजकान् शतमिन्नु शरदः अदो यद्ब्रह्मविलपम् पितृणाम् च यमस्य च वरुणस्याश्विनोरग्नेः मरुताम् च विहायसाम् कामप्रयवणम् मे अस्तु सह्येवास्मि सनातनः इति नापो ब्रह्मश्रवो रायोधनम् पुत्रानापो देवीरिहाहिता विशेष्णीम् गृध्रशेष्णीम् च अपेतो निररृतिगम् हथः परिबाधग्विश्वेतकुक्षम् निजङ्घगम् शबलोदरम् सतान् वाच्याजजासः अग्नेनाशय सन्दृशः ईर्ष्या सूजे बुभुक्षा मन्यम् कृत्याम् च दीधिरे रथेन तिगुम् शुकावता अग्नेनाशय सन्दृशः पर्जन्याय प्रगायत दिवस्पुत्राय मेघुषे स नो यवसमिच्छत् इदम् वचः पर्जन्याय स्वराजे हृदो अस्त्वन्तरम् तद्युयोत वयोभोर्वातो विश्वकृष्टयः सन्त्वस्मे सपिप्पला ओषधेर्देवगोपाः यो गर्भमोषधीनाम् गवान् कृणोत्यर्वताम् पर्जन्यः पुरुषीणाम् पुनर्मामेत्विन्द्रियम् पुनराजः पुनर्भगः पुनर्ब्राह्मणमेतु मा पुनर्द्रविणमेतु मा यन्मेद्यरेतः पृथिवीमस्तान् यदोषधीरप्यसरद्यदापः इदम् तत्पुनरादधे दीर्घायुत्वाय वर्चसे यन्मेरेतः प्रसिच्यते यन्म आजायते पुनः तेन माममृतम् कुरु तेन सुप्रजसम् कुरु अभ्यस्तिरोधा जायत तव वै श्रवणः सदा तिरोधे हि सपत्नान्नः ये अपोष्णन्ति केचन त्वाष्ट्रीम् मायाम् वै श्रवणः रथगुम् सहस्रबन्धुरम् पुरुश्चक्रगुम् सहस्राश्वम् आस्थायाहिन बलिम् यस्मै भूतानि बलिमावहन्ति धनङ्गावो हस्ति हिरण्यमश्वान् असामसुमतो यज्ञजस्य श्रियम् बिभ्रतोन्नमुखीम् विराजम् सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ स तद्वाट्टारगमन्ता सगम्हार्यन्नगरन्तव इति मन्त्राः
कल्पोत ऊर्ध्वम् यदि बलिगम् हरेत् हिरण्यनाभये वितुदये कौबेराजायम् बलिः सर्वभूताधिपतये नम इति अथ बलिगम् हत्वोपतिष्ठेत क्षत्रम् क्षत्रम् वैश्रवणः ब्राह्मणा वयज्ञस्मः नमस्ते अस्तु मामाहिगुंसेः अस्मात्प्रविश्यान्नमध्यीति अथ तमग्निमादधीत यस्मिन्ने तत्कर्म प्रयुञ्जीत तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भुवः स्वः सर्वेषाम् लोकानामाधिपत्येऽसीदेति अथ तमग्निमिन्धीत यस्मिन्ने तत्कर्म प्रयुञ्जीत तिरोधा भूस्वाहा तिरोधा भुवः स्वाहा तिरोधा स्वस्वाहा तिरोधा भूर्भुवः स्वस्वाहा यस्मिन्नस्य काले सर्वा आहुतेर्हुता भवेयुः अपि ब्राह्मणमुखीनाः तस्मिन्नह्नः काले प्रयुञ्जीत परःसुप्तजनाद्वेऽपि मा स्म प्रमाद्यन्तमाध्यापयेत् सर्वार्था सिद्ध्यन्ते य एवम् वेद क्षुध्यन्निदमजानताम् सर्वार्था न सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तर्हृदये श्रितः तस्मा इममग्रपिण्डम् जुहोमि समेऽर्थान्मा विबधीत् मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयम् वैश्रवणाय कुर्महे स मे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागम् शतधाहि समाहितासो सहस्रधायसम् शिवा नः सन्तमा भवन्तो दिव्या आप ओषधयः सुमृडेका सरस्वती मा ते व्योमसन्दृशी संवत्सरमेतद्व्रतम् चरेत् द्वौ वा मासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिशवनमुदकोपस्पर्शे चतुर्थकालपानभक्तः स्यात् अहरहर्वाभैक्षमश्रीयात् औदुम्भरेभिः समिद्भिरग्निम् परिचरेत् पुनर्मामैत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरग्भिः कार्यम् कुर्वीत असञ्चयवान् अग्नये वायवे सौर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्यवदादेशः अरुणाः काण्डऋषयः अरण्ये धीरन् भद्रम् कर्णेभिर्जिद्वे च पित्वा महानाम्नेभिरुदगम् सर्गस्पर्श तमाचार्यो दद्यात् शिवानः सन्तमेत्योषधीरालभते सुमृणीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणा ककुम् संवासश्च क्षौमम् अन्यद्वा शुक्लम् यथाशक्ति वा एवग्रस्वाध्यायधर्मेण अरण्ये धीयीत तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति भद्रम् दधातु ॐ शान्तिश्शान्तिश्शान्तिः इति तैत्रिय आरण्यः प्रथमप्रश्नः समाप्तः।